रामेति रामामृतं ते सदा राममानन्दनिःशन्दकन्दं पिबन्तं नमन्तं सुदन्तं हसन्तं हनुमन्तमन्तर्भजेतं नितान्तं हरलीलावताराय शङ्कराय वरोजसे कैवल्यकलनाकल्पतरवे गुरवे नमः। चैतन्यम् आधारीकृत्य अस्माभिः प्रातरारभ्य एतावत्पर्यन्तं प्रायः 7 विषयेषु विशेषरूपेण चर्चा कृता। अहं पुनरावर्तनं कर्तुं नेच्छामि। किं भविष्यत्काले वा अस्माभिः एतेन प्रकारेण चिन्तयितुं शक्यते। इदानीं या चर्चा संवृत्ता आधारः तत्र कोऽपि नास्ति सन्देहः। तेनैव सह यथा अस्माकम् उपनिषत्सु चिन्तनं कृतवन्तः तथा विज्ञानक्षेत्रे अपि अथवा गणितक्षेत्रे अथवा शरीरशास्त्रे सर्वत्र एतेन प्रकारेण चैतन्यविषये वयं चिन्तयितुं शक्नुमः किम् इति मम तु कदाचित् विचारः मनसि भवति। अहम् उदाहरणार्थं कथयामि। प्रायः भवन्तः सर्वे जानन्त्येव बृहदारण्यके 3 अध्याये एकं सहजम् उदाहरणम् अतिसरलम् उशस्तब्राह्मण प्रकरणे भवति। उशस्तः शिष्यः याज्ञवल्क्यः गुरुः। उशस्तः साक्षात् पृच्छति याज्ञवल्क्यं भवता यदुक्तम् आत्मनः विषये चैतन्यविषये मां दर्शयतु। कथं दर्शनीयमित्युक्ते यथा एका गौः भवति गां स्पृष्ट्वा इयं गौः इति वयं कथयामः खलु, तथैव चैतन्यविषये अपि मां दर्शयतु पर्याप्तं। शृङ्गं गृहीत्वा एवं शृङ्गग्राहिकतया इति अत्यन्तं प्रसिद्धं। दर्शयतु इति सः पृच्छति। मन्त्रे तथैव अस्ति, भाष्येपि तथैव अस्ति। किन्तु उत्तरं याज्ञवल्क्येन नैव शक्यते इति उक्तं। तद्विषये भाष्यकाराः तत्र संवादं कुर्वन्ति अमोघं। किमर्थं नैव शक्यते इति विषये विश्लेषणं कृत्वा याज्ञवल्क्यस्य अभिप्रायं भाष्यकाराः तत्र कथयन्ति। अहं विवरणं वक्तुं न गच्छामि, यतोहि समयस्य सीमा अस्ति इति कारणतः। किन्तु एतानि उदाहरणानि यदि अस्माकं पुरतः भवन्ति चैतन्यविषये अन्येषां वस्तूनां विषये यथा उपनिषत्सु विभागः कृतः, चैतन्यस्य लक्षणं प्रथमं वदन्ति उपनिषत्सु। सत्यं ज्ञानम् अनन्तं ब्रह्म भवतु अथवा सच्चित् आनन्दः भवतु, आनन्दः भवतु, आनन्दो ब्रह्मेति व्यजानात् इत्यादि विषयेषु इत्यादि सन्दर्भेषु प्रज्ञानं ब्रह्म। एवमेव लक्षणम् उक्त्वा तद् विहाय तद्भिन्नं तस्य लक्षणं किम् इत्यपि च वदन्ति। तस्य जडशब्देन निर्वचनं कृतवन्तः। अतः नामरूपद्वारा अस्माभिः यदनुभूयते प्रपञ्चः तद्विषये निर्णयः प्रपञ्चे यत्किमपि भवतु तत्सर्वं जडकोष्ठे जडविभागे एव प्रविशति। कारणं सर्वं तत्र विवरणं दत्तं। तद्विहाय भिन्नं तु चैतन्यं। तत्र कथम् अस्माभिः ज्ञातव्यम् इति विषये चर्चा कृता, महती चर्चा कृता, प्रयोगाः दर्शिताः। तद्वारा अन्ततो गत्वा अयमेक एव मार्गः इति मार्गस्य विषयेपि निश्चयः कृतः वयं जानीमः। कः मार्गः? नेति नेति इति मार्गः। तद्विहाय अन्यः कोऽपि मार्गः नास्ति। यतः यतो वाचो निवर्तन्ते अप्राप्य मनसा सह। इदमेव वाक्यम्, अयमेव मन्त्रः इति कारणतः अतिसरलतया उपनिषत्सु नेति मार्गः कः इत्यपि च दर्शितः। श्रीशङ्करभगवत्पादाः तमेव मार्गं स्व उपदेशेष्वपि भाष्ये तु अतिस्पष्टतया उक्तवन्तः। सरलेषु उपदेशेषु अपि उदाहरणार्थं 10 श्लोकी अस्ति। 10 श्लोक्यां किं कथयन्ति भगवत्पादाः? आरम्भे एव न भूमिर्न तेजो न तोयं न वायुः नखं वा नेन्द्रियं। एतानि सर्वाणि न केवलं तेषां समूहः, शरीरादिकं पञ्चभूतैः निर्मीयते शरीरं,
एतत् सर्वं चेतनं भवितुं नार्हति. कारणं किम्? अनैकान्तिकत्वात्. अस्माकम् एतद् अत्यन्तं मुख्यं. विज्ञानम्, आधुनिकविज्ञानं मनसि स्वीकृत्य यदा चिन्तनं कुर्मः, अत्र उपनिषत्सु उक्तं यदस्ति, उक्तः हेतुः अस्ति भगवत्पादः अनैकान्तिकत्वात्. एते सर्वे स्थिरतया कदापि न दृश्यन्ते, कस्यापि अनुभवे नास्ति. चैतन्यं तु सदा सर्वदा स्थिरमेव भवति. अतः एतत् सर्वं चैतन्यं भवितुं नार्हति. तर्हि किमस्ति प्रपञ्चे? किमपि नास्ति, केवलं शून्यमेव इति चेत् तदा कथयन्ति भगवत्पादाः सुषुप्त्यैकसिद्धः. तथा वक्तुं न शक्यते. सुषुप्तौ चैतन्यम् अस्ति इति अस्माभिः सर्वैः ज्ञायते. तस्य उदाहरणस्य विवरणस्य आवश्यकता नास्ति. अनन्तरं कथयन्ति तदेको वशिष्ठः शिवः केवलोऽहम्. एवं चैतन्यस्य अवगमने सौलभ्यं भगवत्पादाः उपनिषत्सु यानि उदाहरणानि उक्तानि तानि सर्वाणि स्वीकृत्य केवलं 10 श्लोकेषु भगवत्पादैः उपदेशः कृतः. किं ज्योतिस्थो भानुमान् एकस्मिन् श्लोकेऽपि उक्तवन्तः. एवं सर्वत्र अस्माभिः वयं द्रष्टुं शक्नुमः. अस्माकम् इदानीम् आवश्यकं वर्तमानकाले भविष्यत्काले च इदानीं यथा कम्प्यूटर् विषये इत्यादि अस्माभिः चर्चा कृता खलु. स्वामिभिः बहु सम्यक् उक्तं. तद् पुनः स्वामिनः आत्मप्रियानन्दाः अपि तत् स्मारितवन्तः. कम्प्यूटर् द्वारा किं कर्तुं शक्नुमः, किं कर्तुं न शक्नुमः इति स्पष्टतया विभागं तैः दर्शितम्. इति कारणतः अस्माभिः तदेव कम्प्यूटर् उपयुज्य, तदेव AI उपयुज्य कथं चैतन्यपर्यन्तं गन्तुं शक्यते नेति मार्गमवलम्ब्य. साधनं तु AI, साधनं तु कम्प्यूटर्. एवं भवितुम् अर्हति किम् इति अस्माभिः यदि चर्चा क्रियते, समग्रस्य जगतः नूतनः विषयः दत्तः एव भवति. इदानीं चैतन्यस्य अन्वेषणं कुर्वन्तः सन्ति विज्ञानिनः, वयं जानीमः. भिन्नमार्गेण कुर्वन्तः सन्ति इति कारणतः चैतन्यम् अस्ति नास्ति इति विषये सर्वदा भ्रमः विज्ञानिनां मनसि. महत् संशोधनं तैः क्रियमाणमस्ति, कृतमपि अस्ति. अथापि चैतन्यविषये तदस्ति नास्ति इति वक्तुं महान् क्लेशः. तदेव एतेन मार्गेण सैन्स् स्वीकृत्य तदङ्गीकृत्य यदि संशोधनं क्रियेत तदा अवश्यं चैतन्यम् अस्ति इति प्रतिपादयितुम् अवश्यं शक्नुमः. तेन किं भवति, वर्तमानकाले भविष्यत्काले ये भवन्ति जनाः, युवानः विशिष्य, ते अवश्यं सन्मार्गे गच्छन्ति. तद् अत्यन्तं मुख्यं. भगवत्पाद तैत्तिरीय उपनिषदि कथयन्ति खलु, सन्तमेनं ततो विदुः इति यदा मन्त्रः भवति, असन्नेव स भवति इति मन्त्रस्य आरम्भः, तदा भगवत्पादः स्पष्टं कथयन्ति. किमर्थम् उपनिषत् एवं कथयति इत्युक्ते, यः सत्पदार्थः अस्ति इति स्वीकरोति, निश्चिनोति, तदा अवश्यं सः सन्मार्गे गच्छति. सन्मार्गे यदा गच्छति अवश्यं सः आनन्दे तिष्ठति, जन्मनः सार्थक्यम् अनुभवति, नास्ति तत्र सन्देहः. इति उपनिषदां प्रयत्नः इति भगवत्पादः. अतः विज्ञानं स्वीकृत्य अस्माकं युवकाः, विद्यार्थिनः अथवा बालकाः सर्वे चैतन्यम् अस्ति इति विषये विज्ञानमपि एवं कथयति इति तेषां मनसि यदा दृढः विचारः भवति, दृढा भावना भवति, तदा अवश्यं सर्वे सहजरूपेण तद् ज्ञातुं किं करणीयमिति पृच्छन्ति. पश्यन्तु, तदा अस्माभिः वक्तुं शक्यते अयं मार्गः सन्मार्गः एव समीचीनः. तदा वयम् आनन्दे स्थातुं शक्नुमः. चैतन्यम् आनन्दं सर्वं समानं, केवलं भिन्नं भिन्नं पदम्. इति अस्माकं सदा एतादृश सेमिनार्, गोष्ठी, सभाः, वादः, चर्चा इत्यादिद्वारा अतिशीघ्रं यदि अस्मिन् विषये वयम् एकम् अभिप्रायं प्राप्तुं शक्नुमः, तदा वर्तमानकालस्य भविष्यत्कालस्य समाजस्य महते उपयोगाय इत्यत्र न सन्देहः. तद्विषये अद्यतनगोष्ठी इमो तु अत्यन्तं सन्तोषं जनितवती. कारणम्
भिन्नभिन्नप्रकारेण युवकाः स्वामिनः अपि अत्र उपस्थापितवन्तः। ये विषये मध्ये मध्ये आत्मप्रियानन्दः अस्माकं स्पष्टं भवति इति कारणतः स्वप्रश्नान् उत्थाप्य तद्वारा उत्तरं वाचयितुं प्रयत्नं कृतवन्तः। स्वामिनः अत्यन्तं शान्तरूपेण कम्प्यूटर् विषये पूर्णं चित्रं दत्तवन्तः। तस्य महत्त्वमपि उक्तवन्तः, तस्य सीमा कुत्र इत्यपि दर्शितवन्तः। एतद् अत्यन्तम् आवश्यकं। तदद्य गोष्ठ्याम् अहं दृष्टवान्। अतः अद्यतनगोष्ठी मम तु अत्यन्तं सन्तोषं जनितवती इत्यत्र नास्ति सन्देहः। अहं तु प्रवासे अस्मि। शाङ्करज्योतिप्रकाशः इति कार्यं स्वीकृत्य तन्मध्ये अत्र आगमनं तु अस्ति एव, अत्र सन्देहः एव नास्ति। तदा आत्मप्रियानन्दाः तेषां मम विषये अत्यन्तम् अभिमानः। कारणं किमित्युक्ते एकमेव कारणम्, अयं स्वामी भगवत्पादानां विषयं स्वीकृत्य इतस्ततः अटति, स्वकार्यं तत्र कुर्वन् भवति इति तेषां विषये महान् अभिमानः बहुः कालात्। अतः ते यदा यदा अहम् अत्र कोल्कत्ता आगच्छामि अवश्यं स्वागतं, ततः आगच्छन्तु इति स्वागतमपि तैः व्याहृतम् इति कारणतः इदानीं द्वितीयवारम् अहम् अत्र आगत्य गोष्ठ्यां भागं वहन्नस्मि। ते तथैव अस्माकं वर्तमानकालीनाः कुलपतयः तेपि अद्य अत्र भागम् ऊढवन्तः। अन्येपि स्वामिनः अत्र सन्ति। बेलूरुमठस्य ये प्रमुखाः अध्यक्षाः भवन्तु, कार्यदर्शिनः भवन्तु, सर्वे विशेषरूपेण एतद् आयोजनार्थं तथा मम वासार्थं मम आराधनानिमित्तं सर्वस्य व्यवस्थाः विषये अतीव सम्यक्तया विचिन्त्य कृतवन्तः इति कारणतः अहं विशेषरूपेण सर्वेषां नारायणस्मरणानि अस्मिन् सन्दर्भे कथयामि। वेदान्तभारतीविषयेपि स्वामिनां विशेष आदरः। कारणम् एतादृश्यः गोष्ठ्यः अयोध्यायां द्वित्रिवारं वयम् आयोजितवन्तः। तस्मिन् सन्दर्भे स्वयं ते आगताः। तत्र एकं तैः वाक्यम् एवम् उक्तम्, इतः परं यत्र कुत्रापि एतादृशं भवतु, यदि शङ्करभारतीस्वामिनः आह्वानं यच्छन्ति अहम् अवश्यं तत्र आगच्छामि। देशस्य यत्र कुत्रापि कोणे भवतु अहं तत्र भागं वहामि। यतः शङ्करभगवत्पादानां विषये एवं विचारान् जनानां पुरतः उपस्थाप्यं चेत् मम तु अत्यन्तम् इष्टम् इति तैः उक्तमासीत्। तथैव इदानीं कुर्वन्तः अपि सन्ति इति कारणतः अहं विशेषरूपेण पुनः नारायणस्मरणानि कथयन् मम वाक्यानि समापयितुम् इच्छामि। तद्दृष्ट्या चिद्रूपमिति वयम् एकं कार्यम् आरब्धवन्तः चैतन्यविषये एव। सैन्स् इत्यादिकं स्वीकृत्य तद्विषये विवरणं सर्वम् अस्माकं ट्रस्टी मध्ये एकः डॉक्टर रविशङ्कर्, अपरः ट्रस्टी अस्ति श्रीमान् राजेश कृष्णस्वामी महोदयः। ते अनन्तरं भवद्भिः सह वार्तालापं कुर्वन्ति, स्वामिभिः सह अपि वार्तालापं कुर्वन्ति। अत्र ये इदानीं युवानः सन्ति, विज्ञानिनः, तेषामपि सहकारः अत्यन्तम् अपेक्षितः अस्ति इति प्रकटयित्वा अत्र सन्ति। सत्यं सत्यम्। अतः सर्वेषां सहकारः अपेक्षितः इति एतावदुक्त्वा अहं वाक्यानि समापयामि। हर नमः पार्वतीपतये, हर हर महादेव। सीताकान्तस्मरणं जय जय राम।